अथ श्रीमातङ्गी हृदयप्रारम्भः। एकदा कौतुकाविष्टा भैरवं भूतसेवितं भैरवी परिपप्रच्छ सर्वभूतहिते रता। श्रीभैरवोवाच भगवन् सर्वधर्मज्ञ भूतवात्सल्यभावन अहं तु वेतुमिच्छामि सर्वभूतोपकारकं केन मन्त्रेण जप्तेन स्तोत्रेण पठितेन च सर्वथा श्रेयसां प्राप्तिर्भूतानां भूतिमिच्छताम्। श्रीभैरवोवाच शृणु देवी तव स्नेहा प्रायो गोप्येमपि प्रिये कथयिष्यामि तत्सर्वं सुखसम्पत्करं शुभं पठतां शृण्वतां नित्यं सर्वसम्पत्तिदायकं विद्येश्वर्यसुखावाप्ति मङ्गलप्रदमुत्तमं मातङ्ग्या हृदयं स्तोत्र दुःखदारिद्र्यभञ्जनं मङ्गलं मङ्गलानां च ह्यस्ति सर्वसुखप्रदम्। अस्य श्रीमातङ्गी हृदयस्तोत्रमन्त्रस्य दक्षिणामूर्तिऋषिः विराट्छन्दः मातङ्गी देवता ह्रीं बीजं हूं शक्तिः क्लीं कीलकं सर्ववाञ्छितार्थसिद्धये पाठे विनियोगः ऋष्यादिन्यासः। दक्षिणामूर्तिऋषये नमः शिरसि विराट्छन्दसे नमः मुखे मातङ्गी देवताये नमः हृदि ह्रीं बीजाय नमः गुह्ये हूं शक्तये नमः पादयोः क्लीं कीलकाय नमः नाभो विनियोगाः नमः सर्वाङ्गे। ॐ ह्रीं हृदयाय नमः ॐ क्लीं शिरसे स्वाहा ॐ हुं शिखाय वषड ॐ ह्रीं नेत्रत्रजाय वषड ॐ क्लीं कवचाय हुं ॐ हुं अस्त्राय फट। कराङ्गन्यासः ॐ ह्रीं अङ्गुष्ठाभ्यां नमः ॐ क्लीं तर्जनीभ्यां नमः ॐ हुं मध्यमाभ्यां नमः ॐ ह्रीं अनामिकाभ्यां नमः ॐ क्लीं कनिष्ठिकाभ्यां नमः ॐ हुं करतलकरपृष्ठाभ्यां नमः। अथ ध्यानं। श्यामां शुभ्रां शुभालां त्रिकमलनयनां रत्नसिंहासनस्थां भक्ताभीष्टप्रदात्रीं सुरनिकरकरा सेव्यकञ्जाघ्रियुग्मां नीलां भोजां शुकान्तिं निशिचरनिकरा रण्यदावाग्निरूपां पाशं खड्गं चतुर्भिर्वरकमलकरे खड्गचाङ्कुशाञ्च। नमस्ते मातङ्गे मृदुमतितन्वे तनुमतां परश्रेयोदाये कमलचरणध्यानमनसा सदा संसेव्याये सदसि विबुधैर्दिव्यधिशनैर्दयार्धाये दिव्ये दुरितदलनो दण्डमनसे। परं मातस्ते यो जपति मनुमौव्यग्रदया कवित्वं कल्पानां कलयति सुकल्पः प्रतिपदम् अपि प्रायो रम्यामृतमयपदा तस्य ललिता नटिं मन्या वाणी नटति रसनायां च लपिता। तव ध्यायन्तो ये वपुरनुजपन्ति प्रबलितं सदा मन्त्रं मातर्न हि भवति तेषां परिभवः। कदम्बानां मालां शिरसि तव युञ्जति सदजे भवन्ति प्रायस्ते युवतिजनयूथस्ववशगाः। सरोजे साहस्रे सरसिजपन्द्वन्द्वमपि ये सहस्रं नामोक्ता तदपि तव देङ्गं मुनिमितं। पृथङ् नाम्नां तेनायुवतलीमर्चित खलु ते। सदा देवव्रात प्रणमितपदाम्भोजयुगलाः तव प्रीत्ये मातर्तदतिबलिमाधाय बलिना। समत्सं मासं वां सुरुचितचितं राजरुचितं सुपुण्याये स्वान्तस्वचरणमोदे करसिका। अहो भाग्यं तेषां त्रिभुवनमलं वश्यमखिलं। लसल्लोलश्रोत्राभरणकिरणक्रान्तिकलितं मितस्मित्यापन्न प्रतिभितमन्नं विकरितं। भुजां भोजं मातस्तव परिलुठभ्रम्भमधुकरं रमाये ध्यायन्ती त्यजति न हि तेषां सुभुवनं। परश्रीमातङ्ग्या जयति हृदयख्या सुमनसाम् अयं सेव्यसुद्योऽभिमतफलदश्वातिललितः। नरा ये शृण्वन्ति स्तवमपि पठन्ति मम निशं न तेषां दुःप्राप्यं जगति यत्।